शन्नो मित्रस्यं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ अथ पुरुषो वै नारायणो गामयतः प्रजासृजेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणादेव समुत्पद्यन्ते नारायणा प्रवर्तन्ते नारायणे प्रणीयन्ते एतद्ऋग्वेदशिरो योधेते ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः चक्रश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायणदेवेदगुं सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देवदेको नारायणः तद्वितीयोऽस्ति कश्चिदो य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति एतद्यजुर्वेद शिरो योधेते ओमित्यग्रे व्याहरेत् नमगिति पश्चात् नारायणायेत्यपरिष्टात् ओमित्येकाक्षरं नमगिति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येते अणबभ्रुवः सर्वमायुरेते विन्दते प्राजापत्यं रागस्पोषं गौपत्यमो ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुतगिते य एवं वेद एतत्सामवेदशिरो योधेते तद्यगानं तं ब्रह्मपुरुषं प्रणवस्वरूपम् अकारमुकारमकारगिति तानेकदा समभरत्तदेतदोमिति यमुक्त्वा मुच्यते योगी जन्मसंसारबन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनं तस्मात् तडिताभमात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणं कारणरूपमकारपरब्रह्मो एतदधर्वशिरो योधेते
प्रातरधेयानो रात्रिकृतं पापं नाशयते सायमधेयानो दिवसकृतं पापं नाशयते सायं प्रातरधेयानः पापो भवति माध्यं दिनमादित्याभिमुखो धेयानः पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषतो सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः